द्वितीयोऽध्यायः विनियोगः। ॐ मध्यमचरित्रस्य विष्णुऋषिः महालक्ष्मीर्देवता उष्णिकछन्दः शाकम्भरीशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। द्वितीयोऽध्यायः विनियोगः। ॐ मध्यमचरित्रस्य विष्णुऋषिः महालक्ष्मीदेवता उष्णिकछन्दः शाकम्भरीशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। ध्यानम्। ॐ अक्षस्रक् परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्म जलजं घण्टां सुराभाजनम्। ॐ अक्षस्रक् परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्म जलजं घण्टां सुराभाजनम्। शूलं पाशसुदर्शने च ददतीं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। शूलं पाशसुदर्शने च ददतीं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महिषेऽसुराणामधिपे देवानां च पुरन्दरे। देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महिषेऽसुराणामधिपे देवानां च पुरन्दरे। तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः। तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ। ततः पराजिता देवः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ। यथावृत्तं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशाः कथयामासुर्देवाभिभवविस्तरम्। यथावृतं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशा कथयामासुर्देवाभिभवविस्तरम्। सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति। सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति। स्वर्गान् निराकृतः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना। स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना। एतद्वक्कथितं सर्वमरारिविचेष्टितं शरणं वः प्रपन्नाः स्मो वधस्तस्य विचिन्तयताम्। एतद्वक्कथितं सर्वं मरारिविचेष्टितं शरणं वः प्रपन्नाः स्मो वधस्तस्य विचिन्त्यताम्। इदं निशम्य देवानां वचांसि मधुसूदनः चकार कोपं शम्भुश्च भ्रुकुटीकुटिलाननौ। इदं निशम्य देवानां वचांसि मधुसूदनः चकार कोपं शम्भुश्च भ्रुकुटीकुटिलाननौ। ततोति कोपपूर्णस्य चक्रिणो वदना ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च।
ततोऽतिकोपपूर्णस्य चक्रिणो वदना ततः निश्चक्रामः तेजो ब्रह्मण्णः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छतः अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्तं तद्भूनारी व्याप्तलोकत्रयं त्विषा अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्तं तद्भूनारी व्याप्तलोकत्रयं त्विषा यद्भूचाम्भवं तेजस्तेनाजायत तन्मुखं यां येन चाभवन् केशा बाहवो विष्णुतेजसा यद्भूचाम्भवं तेजस्तेनाजायत तन्मुखं यां येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयन्न तृतयं जज्ञे तथा पावकतेजसा तस्यास्तु दन्ताः सम्भूतः प्राजापत्येन तेजसा नयनतृतयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलयस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दिताः ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकदृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकदृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे ततेषुधि शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे ततेषुधि वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावतात् गजात् वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावतात् गजात् कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुम् कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुम्
समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलं हारम् अजरे च तताम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च क्षीरोदश्चामलं हारम् अजरे च तताम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूराण सर्वबाहुषु नूपुरौ विमलौ तद्वद् ग्रैव्येयकमनुत्तमम् अर्धचन्द्रं तथा शुभ्रं केयूराण सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राणयनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान् पङ्कजां मालां शिरस्युरसि चापराम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान् पङ्कजां मालां शिरस्युरसि चापराम् अददर्जलदिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च अददर्जलदिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धत्ते यः पृथिवीम् इमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तदा नागहारं ददौ तस्यै धत्ते यः पृथिवीम् इमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोचैः साटहासं मुहुर्मुहुः तस्या नादेन घोरेण कृत्स्नमापूरितं नभः सम्मानिता ननादोचैः साटहासं मुहुर्मुहुः तस्या नादेन घोरेण कृत्स्नमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानभूत चुक्षुभुः सकलालोकाः समुद्राश्च चकम्पिरे अमायतातिमहता प्रतिशब्दो महान्भुता चुक्षुभुः सकलालोकाः समुद्राश्च चकम्पिरे चचाल वसुधा चेलुः सकलाश्च महीधराः जयती देवाश्च मुदा तामूचुः सिंहवाहिनीम् चचाल वसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा तामूचुः सिंहवाहिनीम् तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धा किल सैन्यास्ते समुत्तस्तुरुदायुधाः आह किमेतदिति क्रोधादाभाष्य महिषासुरः सन्नद्धा किल सैन्यास्ते समुत्तस्तुरुदायुधाः किमेतदिति क्रोधादाभाषय महिषासुरः अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः
सददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा अभ्यधावततं शब्दम् अशेषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बरां शोभिताशेषपातालां धनुर्ज्यानिस्वनेन ताम् पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बरां शोभिताशेषपातालां धनुर्ज्यानिस्वनेन तां दिशो भुजसहस्रेण सम्मन्ताद् व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्या सुरदृशां दिशो भुजसहस्रेण समन्ताद् व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्या सुरदृशां शस्त्रास्त्रैर्बहुधा मुक्तैरादिपितदिगन्तरं महिषासुरसेनानीश्चिक्षुराख्यो महासुरः शस्त्रास्त्रैर्बहुधा मुक्तैरादिपितदिगन्तरं महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुक्तैः षड्भिरुदग्राख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनूः पञ्चाशद्भिश्च नियुतैरसिलोमा महासुरः अयुध्यतायुतानां च सहस्रेण महाहनूः पञ्चाशद्भिश्च नियुतैरसिलोमा महासुरः अयुतानां शतैश्षड्भिर्भाष्कलो युयुधे रणे गजवाजिसहस्रौघैरणेकैः परिवारितः अयुतानां शतैषड्भिर्भाष्कलो युयुधे रणे गजवाजिसहस्रौघैर्नेकैः परिवारितः वृतो रथानां कोटया च युद्धे तस्मिन् अयुध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः वृतो रथानां कोटया च युद्धे तस्मिन्नयुध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथानागहयैर्वृताः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागह्यैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तीनां तथा युयुधुस्संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तीनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचित् चिक्षुपः शक्तिः केचित् पाशांस्ततापरे युयुधुस्संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्चिक्षिपुशक्तिः केचित् पाशांस्ततापरे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमोः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका
देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमोः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुतसटो देव्या वाहनकेसरी मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुतसटो देव्या वाहनकेसरी चचार सुरसैन्येषु वनेष्विव हुताशनः निःश्वासान् मुमुच्चेयांश्च युध्यमाना रणेऽम्बिका चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान् मुमुचेयांश्च युध्यमाना रणेऽम्बिका त एव सद्यः सम्भूता गणाः शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासिपट्टिशैः त एव सद्य सम्भूता गणा शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासिपट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः अवादयन्त पट्टहान् गणाः शङ्कास्ततापरे नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः अवादयन्त पट्टहान् गणाः शङ्कास्ततापरे मृदगांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः मृदगांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजगान् महासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् खड्गादिभिश्च शतशो निजघान् महासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुवि पाशेण बद्ध्वा चान्यान् अकर्षत् केचित् द्विधा कृतास्तीक्ष्णैः खड्गपातैस्ततापरे असुरान् भुवि पाशेण बद्ध्वा चान्यान् अकर्षयत् केचित् द्विधा कृतास्तीक्ष्णैः खड्गपातैस्ततापरे विपोथिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरं मुसलेन वृषं हताः विपोथिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरं मुसलेन वृषं हताः केचिन्निपतिता भूमौ भिन्नाशूलेन वक्षसि निरन्तराः शरौघेण कृताः केचिद्रणाजिरे केचिन्निपतिता भूमौ भिन्नाशूलेन वक्षसि निरन्तरा शरौघेण कृताः केचिद्रणाजिरे शेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनः केषाञ्चित् बाहवश्चिन्नग्रीवास्ततापरे शेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चित् बाहवश्चिन्नाश्चिन्नग्रीवास्ततापरे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विचिन्नजङ्गास्त्वपरे पेतुरुवर्यां महासुराः शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः
विचिन्नजङ्गा स्वपरे पेतुरुर्व्यां महासुराः एकबाह्वक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः एकबाह्वक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धा युयुधुर्देव्या गृहीतपरमायुधाः न नृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धा युयुधुर्देव्या गृहीतपरमायुधाः न नृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्चिन्न शिरसः खड्गशक्तिरिष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः कबन्धाश्चिन्न शिरसः खड्गशक्तिरिष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्या साभवत्तत्र यत्राभूतस्महारणः पातितैरथनागाश्वैर्सुरैश्च वसुन्धरा अगम्या साभवत्तत्र यत्राभूतस्महारणः शोणितौद्या महानद्यः सद्यस्तत्र प्रसुत्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां शोणितौद्या महानद्यः सद्यस्तत्र प्रसुत्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां शणेन तन्महासैन्यम् असुराणां तथाम्बिका निन्येषयं यथा वह्निस्तृणदारुमहाचयं शणेन तन्महासैन्यम् असुराणां तथाम्बिका निन्येषयं यथा वह्निस्तृणदारुमहाचयं स च सिंहो महानादम् उत्सृजन् धृतकेसरः शरीरेभ्यो मरारीणाम् असूनिव विचिन्वति स च सिंहो महानादम् उत्सृजन् धृतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यतैषां तुतुषुर्देवाः पुष्पवृष्टिमुचो दिवि ॐ देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तुतुषुर्देवाः पुष्पवृष्टिमुचो दिवि ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम 2. अध्यायः।